श्रीगणेशाय नमः। अथ श्रीवराह स्तोत्रम्। जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्ते सुनिलिल्युरध्वरास् तस्मै नमः कारणशूकराय ते। रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं। छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम्। श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे। प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः। जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते। सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः। सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः। नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने। वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधर भुः सभूधरा। यथा वनान्निः शरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी। त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दत्ताधृतेन ते। चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता। विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा। कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं। न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयम्। सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः। स वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः। यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम्। जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः। यद्रोमगर्ते सुनिलिल्युरध्वरास् तस्मै नमः कारणशूकराय ते। रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं। छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम्। श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे। प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम्। दीक्षानुजन्मोपसदः शिरोधरं
त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतुः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सं जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणशूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रं श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतुः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी
त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सं जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतो दत्ता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डले नाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्
विमृज्यमाना भृशमीशपाविताः सौ वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम् जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणशूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः शरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः सौ वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम् जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणशूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे
प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपशदः शिरोधरम् त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः सौ वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम् जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणशूकरायते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपशदः शिरोधरम् त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता
विराजते भूधरभुः स भूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः स वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सं जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणशूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रं श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हि ते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः स भूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं
विधुन्वता वेदमयं निजं वपुर जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः सौ वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सं जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वं घ्रिषु चातुर्होत्रं श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रं दीक्षानुजन्मोपसदः शिरोधरं त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतुः सभ्यावसथ्यं चितयोऽसवो हि ते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयं विधुन्वता वेदमयं निजं वपुर जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः सौ वै बत भ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सं जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकं छन्दांसि यस्य त्वचि बर्हिरोम
स्वाज्यं दृशि त्वङ्घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरम् त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने वैराग्यभक्त्यात्मजयानुभावित ज्ञानाय विद्यागुरवे नमो नमः दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ताधृतेन ते चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा कः श्रद्धधीतान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणम् न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयम् विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयं सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः सो वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम् जितं जितं ते जितयज्ञभावन त्रयीं तनुं स्वां परिधुन्वते नमः यद्रोमगर्ते सुनिलिल्युरध्वरास्तस्मै नमः कारणसूकराय ते रूपं तवेतन्ननु दुष्कृतात्मनां दुर्दर्शनं देव यदध्वरात्मकम् छन्दांसि यस्य त्वचि बर्हिरोम स्वाज्यं दृशि त्वङ्घ्रिषु चातुर्होत्रम् श्रुक्तुण्ड आसीत् श्रुव ईशनाशयोः इडोदरे चमसः कर्णरन्ध्रे प्राशित्रमास्ये ग्रसने ग्रहास्तु ते यच्चर्वणं ते भगवन्नग्निहोत्रम् दीक्षानुजन्मोपसदः शिरोधरम् त्वं प्रायणीयो दयनीयदंष्ट्रः जिह्वा प्रवर्ग्यस्तव शीर्षकं क्रतोः सभ्यावसथ्यं चितयोऽसवो हिते सोमस्तुरेतः सवनान्यवस्थितिः संस्था विभेदास्तव देवधातवः सत्राणि सर्वाणि शरीरसन्धिस्त्वं सर्वयज्ञक्रतुरिष्टिबन्धनः नमो नमस्तेऽखिलयन्त्रदेवता द्रव्याय सर्वक्रतवे क्रियात्मने
वैराग्यभक्त्यात्मजयानुभावितो ज्ञानाय विद्यागुरवे नमो नमः। दंष्ट्राग्रकोट्या भगवस्त्वया धृता विराजते भूधरभुः सभूधरा। यथा वनान्निः सरतोदता धृता मतङ्गजेन्द्रस्य सपत्रपद्मिनी। त्रयीमयं रूपमिदं च सौकरं भूमण्डलेनाथ दत्ता धृतेन ते। चकास्ति शृङ्गोढघनेन भूयसा कुलाचलेन्द्रस्य यथैव विभ्रमः। संस्थापयैनां जगतां सतस्थुषां लोकाय पत्नीमसि मातरं पिता। विधेम चास्यै नमसा सह त्वया यस्यां स्वतेजोऽग्निमिवारणावधा। कः श्रद्धधितान्यतमस्तव प्रभो रसां गताया भुव उद्विबर्हणं। न विस्मयोऽसौ त्वयि विश्वविस्मये यो माय इदं ससृजेति विस्मयम्। विधुन्वता वेदमयं निजं वपुर् जनस्तपः सत्यनिवासिनो वयम्। सटाशिखोद्धूतशिवाम्बुबिन्दुभिर्विमृज्यमाना भृशमीशपाविताः। स वै बतभ्रष्टमतिस्तवैष ते यः कर्मणां पारमपारकर्मणः। यद्योगमाया गुणयोगमोहितं विश्वं समस्तं भगवन् विधेहि सम्।